अद्वयं तर्कसंग्रहे कारण विमर्श इति विषयम् अध्यत्य कारणस्वरूपम् इति वयं पठामः। तर्हि कारणस्य लक्षणं किम्? कार्यनियतपूर्ववृत्ति कारणम्। अत्र कारणस्य लक्षणे पदद्वयं वर्तते, नियतः पूर्ववृत्ति इति पदद्वयम्। तर्हि प्रथमं वयं जानीमः किं नियतशब्दस्य को अर्थः, पूर्ववृत्तिशब्दस्य को अर्थः इति। पूर्ववृत्तिशब्दस्य को प्रथमं तावत् नियतशब्दस्य को अर्थः दीपिकायां किमुक्तम्? पूर्ववृत्तिकारणम् इत्युक्ते रासवादौ अतिव्याप्ति स्यादत नियत इति, कि अतिव्याप्तिदोषः अत्र कुत्र? रासवादौ। यदा यदा घट उत्पत्तिर्भवति तदा घट उत्पत्ति पूर्वं रासव विद्यते अस्ति, किन्तु रासव नियत संबंधे, नियत इत्युक्ते किं? नियम युक्तेन न विद्यते रासव तत्र, नियम रूपेण न विद्यते। अतः रासवे अतिव्याप्ति दोष वारणाय लक्षणे नियतः पदः प्रयुज्यते। द्वितीयं किं? पूर्ववृत्ति इति। पूर्ववृत्ति शब्दस्य को अर्थः? अत्र तर्कदीपिकायाम् उक्तं तावत् मात्रे कृते कार्ये अतिव्याप्तिरतः पूर्ववृत्ति इति। कार्ये कुत्र अतिव्याप्तिरतः? अतिव्याप्तिरतः इत्युक्ते अतिव्याप्ति वारणाय तावत् मात्रे कृते कार्ये कुत्र? यदि कार्ये कारणस्य लक्षणे यदि वयं पूर्ववृत्ति शब्द यदि न प्रयुज्यते तर्हि लक्षणं किं भवति? कार्यनियत कारणम्। तर्हि कार्ये कारणयोः मध्ये भेदो न दर्शितः। कारणं सर्वदा किं? कार्यस्य नियतरूपेण पूर्ववृत्ति। पूर्ववृत्ति इत्युक्ते पूर्वक्षणे स्थितिः अथवा पूर्वक्षणे विद्यमानता इति पूर्ववृत्ति।